तन्नो मित्रः संवर्णः तन्नो भवत्पर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि उदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तशीर्षाध्यायः सहनौ यतः सहनौ ब्रह्मवत्सदम् अदादत्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिकमधिविद्यमधिप्रजमध्यात्मं कामघातसंहिता इत्यासक्तते अदादिलोकं पृथिवीपूर्वरूपं गौरुत्तररूपम् आकाशसन्धिः वायुस्सन्तानम् इत्यादिलोकम् अथादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् इत्यादिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्देवासुत्तररूपं विद्यासन्धिः प्रवचनगं सन्तानम् इत्यादिविद्यम् अदादिप्रजम् मातापूर्वरूपं पितोत्तररूपं प्रजासन्धिः प्रजननगं सन्तानम् इत्यादिविद्यम् अदाध्यात्मम् उत्तराहनुपूर्वरूपम् उत्तराहनुत्तररूपं वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् इति मामहासंहिताः एवमेतामहासंहिता व्याख्याता वेद सन्दीयते प्रजया ब्रह्मवच्चसेन अन्नाद्येन सुवर्ग्येन लोकेन यत्सन्दतां ऋषभो विश्वरूपः सन्दोभ्यो अमृतात् सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचक्षुणौ जिह्वा मे मधुमत्तमा कर्णाभ्याम्बूधिविश्रुवं ब्रह्मण कोशोऽधि मेधया विहितः श्रुतं मे भोपाय वहन्ति वितन्वाना पर्वानासीरमात्मनः वासागुंसि मम कावस्य अन्नपाने सर्वदा ततो मे श्रियमावह रोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा येयान्वस्य सोसानि स्वाहा तन्धामघप्रविशानि स्वाहा तमामघप्रविश स्वाहा तस्मिन् सहस्रसागे विवकाकं द्वयमृजे स्वाहा यदा प्रवतायन्ति यदा मासा अहज्जरम् एवं मां ब्रह्मचारिणः सादरायन्तु सर्वतः स्वाहा प्रतिवेदो विक्रमावाहि प्रमावज्यस्व भूर्भुवस्सु परिधिपायेतास्तिस्रो व्याहृतयः आसामुहस्मै चतुर्थीं माघासमस्य प्रवेदयते महैते तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिदिवा अयं लोकः भुवारित्यन्तरिक्षं सुवरित्यसो लोकः
आदित्यः आदित्येन वाव सर्वे लोका महीयन्ते सूर्यदिवा अग्निः उभा इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसाः सर्वाणि ज्योतिः महीयन्ते सूर्यदिवारुदः उभा इति सामानि सुवरिति यजो पुंसि मह इति ब्रह्म ब्रह्मणाभाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः उभ इत्यभानः सुवरिति ध्यानः मह इत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते आवा एताः शतस्रचतुष्टाः शतस्रचतुष्टो व्याहृतयः आयुर्वेद सवेद ब्रह्म सर्वेऽस्मै देवा परिमावहन्ति स एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके स एषस्तनिवावलम्बते सेन्द्रयोनिः यत्रासौखे शान्तो विवर्तते यभोज्यशीर्षकाले भूरित्यग्नौ प्रतिष्ठति उप इति वायौ स्वविद्याविद्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मं प्राणारामं मनः शान्तिसमुद्रममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आभवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो ज्ञानो वानमुदानः समानः चक्षुश्रोत्रं मनोवाक्तग् तत्सर्वमागुन्दग् नावाक्ति मध्या एतदति विशाय ऋषिरवोचद् पान्तं वा इदं सर्वं पान्तेनैव पान्तग् शृणोतीति ओमिति ब्रह्म ओमिति इदं सर्वम् ओमित्येतदनुकृतिहस्तवा आभ्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओमित्यर्पव्यं प्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अगितयस्य स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजापतिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवताराधीधरः तव इति तमो नित्यपौरुषेष्टिः स्वाध्याय प्रवचने ये वेदि नाको मौद्गल्यः तद्धितवः अहं वृक्षं गिरेरिवः वीद्यवृक्षं गिरेरिवः ऊर्ध्वमित्रो वाजिनीवस्ममृतमस्मि रविणगुंसवर्ततं सुमेधा अमृतोक्षितः इति कृतम्भोर्वेदानुवचनं वेदमनुजाचार्योन्येवासन्मनसाये सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः आचार्याय प्रियं गणवाहरुचर प्रजानन्दं मां जसेति स
मत्यान्न प्रमदिगव्यं धर्मान्न प्रमदिगव्यं कुशलान्न प्रमदिगव्यं पूज्यैन प्रमदिगव्यं स्वाध्यायेन प्रवचनाभ्यान्न प्रमदिगव्यं देवकृतकार्याभ्यान्न प्रमदिगव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव नान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुतरितानि तानि त्रयोपास्यानि नो इतराणि एकेशात्मस्वेयागुंसो ब्राह्मणाः येषां त्वया धनेन प्रचोदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं विया देयं संविदा देयं पदयति भारतिनः युक्ता आयुक्ताः अदुष्टा कर्मकामाशुः यदा ते तत्र वर्तेरन्य तदा तत्र वर्तेताः व्याख्यादेषु ये तत्र ब्राह्मणाः संवर्धिनः युक्ता आयुक्ताः अलुष्या कर्मकामाशुः यदा ते एकधनुरासनम् एवमुपासितव्यम् एवमुदैर्भास्यम् छन्नो विघ्नः वरुणः छन्नो भवत्पर्यमा छन्न इन्द्रो बृहस्पतिः छन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते